ओम श्री हरि शरणाष्टकम् ध्येयो वदन्ति शिव मे वही के चिदन्ये शक्तिं गणेशो परे तु दिवाकरं वै रूपैस्तुतैरपि विभासि यत्सत्त्वमेव तस्मात् त्वमेव शरणं मम दीनबन्धो तस्मात् त्वमेव शरणं मम दीनबन्धो। नो सादरो न जनको जननी न जाया नैवात्मजो न च कुलं विपुलं बलं वा संद्रस्यते न किल कोऽपि सहायको मे तस्मात् त्वमेव शरणं मम दीनबन्धो। नोपासिता मदमो पास्य मया महान्त स्थिरथानि चास्किकधिया नहि सेवितानि देवार्चनं च विधिवन् कृतं कदापि तस्मात् त्वमेव शरणं मम दीनबन्धो। दुर्वासनामं सदा परिकर्य सत्यन्ति चित्तं शरीरमपि रोगगणादहन्ति सञ्जीवनं च परहस्यगतं सदैव तस्मात् त्वमेव शरणं मम दीनबन्धो। पूर्वं कृतानि दुरितानि मया तु यानि स्मृत्वाखिलानि हृदयं परिकम्पते मे ख्यात्वा च ते पतितपावनता तु यस्मात् तस्मात् त्वमेव शरणं मम दीनबन्धो। दुःखं जरा जननजं विधि विविधाश्च रोगाः काकस्वशूकर जनिनिर्ये च पातः ते विस्मृतेः फलमिदं विततं हि लोके तस्मात् त्वमेव शरणं मम दीनबन्धो। नीचोऽपि पापवलिलोऽपि विनिन्दितोऽपि ब्रूयात्वाहमिति यस्तु किलैकवारं तं यच्छसि स निजलोकमिति व्रतं ते तस्मात् त्वमेव शरणं मम दीनबन्धो। वेदेषु धर्मवचनेषु तथागमेषु रामायणे अपि च पुराणकदम्बके वा सर्वत्र सर्वविधाना गदितस्त्वमेव तस्मात् त्वमेव शरणं दीनबन्धो तस्मात् त्वमेव शरणं मम दीनबन्धो। इति श्री मत्परमहंस स्वामी ब्रह्मानंद विरचितं श्री हरिशरणाष्टकं सम्पूर्णम्।